ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान अंजनसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्
धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत्
तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना
स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च
दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव
सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः तदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः तदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः तदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः तदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः तदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः तदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः
पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्
वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य
दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति
रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति। रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति। रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति। रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति। रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति। रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति। रणे च विजयी भवेत्। धनं धान्यं भवितस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला। श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना।
स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदतिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च
दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव
सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः
पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर् वायुपुत्रो महाबलः श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्
वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अंजनीसुनुर्वायुपुत्रो महाबला श्रीरामेष्टफाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् धनं धान्यं भवेत् तस्य
दुःखं नैव कदाचन। ॐ हनुमान् अञ्जनसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अञ्जनसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अञ्जनसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अञ्जनसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ हनुमान् अञ्जनसुनुर् वायुपुत्रो महाबला श्रीरामेष्ट फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशेतानि नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनं धान्यं भवेत् तस्य दुःखं नैव कदाचन।